या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आज्ञाय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ आगतेभ्यः सर्वेभ्यः नमस्कारान् व्याहरामि। नमस्कार महोदय। नमस्कारः। दिवाली पर्वणः अपि मम शुभाशयाः प्रणामाश्च। धन्यवादः महोदय। गतवर्गे वयं श्लोकद्वयम् अधीतवन्तः। वसिष्ठः दिलीपं कथम् उपदिशति इति। आदौ सः वदति यत् भवतः मनोरथसिद्धिं समीपे एव अस्ति, यतोहि यथा मया तस्याः नाम्नि उच्चारिते सति सा कल्याणी नन्दिनी पुनः उपस्थिता अभवत्। अदूरवर्तिनीं सिद्धिं राजन् विगणयात्मनः उपस्थितेयं कल्याणी नाम्नि कीर्तित एव यत्। हे राजन्, तव सिद्धिम् अदूरवर्तिनीम् एव विगणय, यतोहि इयं कल्याणी नाम्नि उच्चारिते सति एव उपस्थिता। अतः इयं तो बहु शुभलक्षणं शुभसूचकम् अस्ति इति वसिष्ठः निमित्तज्ञः आसीत्। अनेन सः वक्तुं शक्तवान्। अनन्तरं सः दिलीपं नन्दिन्याः सेवा कथं करणीया इति अपि उपदिशति। वन्यवृत्तिरिमां शश्वत् आत्मानुगमनेन गां विद्यामभ्यसनेनैव प्रसादयितुमर्हसि। त्वया नन्दिन्याः सेवा कथं करणीया इति आदौ गच्छतु इति। वन्यवृत्तिः भवेत् इत्युक्ते किं? सात्विकवृत्तिः भवेत्, मुनिवृत्तिः भवेत्। यथा वने यत्किमपि वस्तूनि प्राप्नुमः तान् स्वीकृत्य एव प्रतिदिनं जीवनयापनं कुर्यात्, भूमौ एव शयनं कुर्यात्। एतादृशं तव आचरणं भवेत्। पुनश्च आत्मानुगमनेन गाम्, त्वया एव गाम् अनुगमनं करणीया, अन्याय न, त्वया एव गमनं करणीयम्। कियत्पर्यन्तं? शश्वत्। शश्वत् इत्युक्ते अत्र आप्रसादात्, यावत्पर्यन्तं सा न प्रसीदति तावत्पर्यन्तं तस्याः अनुगमनं करणीयम्। पुनः एकम् उपमा ददाति अथवा उदाहरणमाध्यमेन वसिष्ठः वदति, विद्याम् अभ्यसनेनैव। यथा विद्या अभ्यासेन अधिगता भवति,
हृदयङ्गमा भवति तादृशम् एव प्रतिदिनम् इमां गाम् अनुगमनं करणीयम् इति वदति। यदा यावत् सः प्रसन्ना न भवति तावत् पर्यन्तं त्वया एवं करणीयम् इति सः उपदिशति। इदानीं श्लोकम् अद्यतनश्लोकत्रयं वयं स्वीकुर्मः। 89तम श्लोकात् आरभ्य वयम् आरम्भं कुर्मः। दृश्यते खलु? आं महोदय। अस्तु, नमस्कारः महोदय। आं महोदय, नमस्कारः। दृश्यते। सर्वेषां स्वागतम्। गोः अनुसरणं करणीयम् इति वसिष्ठः अवदत्। परन्तु कथम् अनुसरणं करणीयम्? भवान् तस्याः स्वामी न परन्तु सेवकः अस्ति इति मनसि निधाय अनुगमनं करणीयम्। सामान्यरीत्या वयं किं पश्यामः, ये गोपालकाः सन्ति ते सामान्यरीत्या गां चारयति। सः यथा गोपालकः बालः अस्ति गां नयति, अत्र गच्छ, अत्र नयति, तत्र नयति, अत्र जलं पिब इति। यदा सायंकाल भवति तदत पुनः गृहं प्रति आगच्छति पुनः। परन्तु अस्मिन् सन्दर्भे त्वं सेवकोऽस्ति इति मनसि निधाय, सेवकः असि, नन्दिनी तव स्वामिनी अस्ति, अतः अनुगमनं करणीयं। यथा सा करोति तदेव त्वया अपि करणीयम्। अस्तु। प्रस्थितायां प्रतिष्ठेता स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः। प्रस्थितायां प्रतिष्ठेता स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः। पुनः भावलक्षणा सप्तम्याः प्रयोगः, सत्सप्तम्याः प्रयोगः वारं वारं कविना क्रियते। यत्र अस्यां प्रतिष्ठायां प्रतिष्ठेताः, एतस्मिन् श्लोके चत्वारि क्रियापदानि सन्ति। एतेषु त्रीणि क्रियापदानि विधिलिङ्गलकारे अस्ति, एकं क्रियापदं लोट्लकारे अस्ति। विध्यर्थं, विधि सूचयति। अत्र अस्यां प्रस्थितायां प्रतिष्ठेताः, यदा इयं नन्दिनी गच्छति त्वमपि गच्छ। अस्यां स्थितायां स्थितिमाचरेः, यदा सा तिष्ठति त्वम् अपि तिष्ठ। अस्यां निषण्णायां निषीद, यथा सा उपविशति त्वमपि उपविश। अस्यां पिताम्भसि पिबेः अप, अपः पिबे इत्युक्ते यथा सा जलं पिबति तस्मिन्नेव समये त्वमपि जलं पिब इति। अस्तु। अत्र किम् अस्ति, सामान्यरीत्या वयं किं पश्यामः, गोपालकः अस्ति, गाम् इतस्ततः चारयति। अन्य सः कुत्रापि वृक्षस्य अधः स्थले तिष्ठति वा शयनं करोति। परन्तु अत्र वसिष्ठेन किम् उक्तं, यत् त्वया अनुगमनं करणीयम्। सा तव स्वामिनी अस्ति, यथा स्वामी करोति तस्मिन् समये त्वया अपि तत्तत् करणीयम् इति। प्रस्थितायां प्रतिष्ठेताः, यदा सा गच्छति त्वमपि गच्छ। यथा सा तिष्ठति त्वमपि तिष्ठ। स्थितिम् आचरेः, आचरेः विधिलिङ्गलकार मध्यम पुरुष। निषण्णायां निषीद, अस्यां निषण्णायां, निषण्णायां उपविष्टायां त्वमपि निषीद। पुनः यस्याम् अस्यां पिताम्भसि,
यथा सा जलं पिबति त्वमपि तस्मिन् समये एव जलं पिब। एवं करोषि तस्मिन् अनेन सा निश्चयेन प्रसन्ना भवति। सामान्यरीत्या इति अर्थस्य श्लोकस्य अर्थः। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीतां भसि पिबेरपः। अपः इति शब्द बहुवचनान्त, सर्वदा बहुवचनान्त शब्द भवति। स्त्रीलिङ्गे पकारान्त शब्दः अस्ति। अप् इति शब्दः प्रथमा विभक्तौ आपः, द्वितीया विभक्तौ अपः। आपः अपः, अब्भिः अभ्यः अभ्यः, अपाम् अप्सु, हे आपः। सप्तसु विभक्तिषु सर्वदा बहुवचनान्ते एव अस्य शब्दस्य प्रयोगः वर्तते। इदानीं पीताम्भसि, पीतम् अम्भं यया सा, जिसके द्वारा पानी पिया गया, ऐसा बहुव्रीहि समास। पीतम अम्भम, अम्भः यया सा, अम्भस् इति नपुंसकलिंग शब्द। पीताम्बसि पिबेरपः, अपः पिबेः इत्युक्ते आत्मनेपदी मध्यम पुरुष लोट्लकार, विधिलिङ्गलकार। अस्तु, तर्हि मया सह कोऽपि अनुवदतु वा, अनुवदति वा श्लोकम्? एकवारम् अहं गायामि, भवान् भवन्तः अपि एकवारम् अनुवदतु। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीतां भसि पिबेरपः। को वदति अत्र? अहं वदामि वा महोदय? अस्तु, आरम्भं करोतु। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः। उत्तमम्। एकवारं पुनः को वदति? आशुतोष महोदय, भवान् वदति वा? महोदय। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति? अहं वदामि वा महोदय? हाँ, वदतु भगिनि। प्रस्थितायां प्रतिष्ठेत स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्बसि पिबेरपः। उत्तमम्। विजया भगिनी वक्तुम् अहं इच्छति वा? वदामि। हाँ, वदतु। प्रस्थितायां प्रतिष्ठेताः स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः। पीताम्भसि, अम्भ अम्भ अस्ति। अम्ब पीताम्भसि पिबेरपः। मम किञ्चित् कण्ठदोषमस्ति। क्षम्यतां महोदय, कापि चिन्ता मास्तु। अस्तु, अस्य पदच्छेदः कः करोति? करोति वा कृष्णप्रिया भगिनी? आं महोदय, प्रयत्नं करोमि महोदय। प्रस्थितायां प्रतिष्ठेताः स्थितायां स्थितिम् आचरेः निषण्णायां निषीदास्यां निषण्णायाम् अत्र पदद्वयम् अस्ति। निषीद अस्यां निषीद अस्यां पीताम्बसि पिबेः अपः वा? उत्तमम्। पिबेः अपः। इदानीं
सन्धिविषये वदति। पिबेः अधिकम् अपः तत्र विसर्गस्य रेफः यतिष्ठेताः स्थिताय स्थितिं अधिकम् आचरेः सवर्णदीर्घसन्धि वा महोदय? कथं भवति? स्थितिम् उक्तवती खलु, मकार हलन्त अस्ति अत्र, तर्हि कथं भवति वदतु। स्थितिं सवर्णदीर्घ न भवति खलु, स्थितिम इति नास्ति, स्थितिम्। स्थितिं संयुक्तवर्ण एव। संयुक्त स्थितिमाचरेः। आचरेः अस्तु महोदय, संयुक्तवर्ण। पुनः निषीदः अस्यां तत्र सवर्णदीर्घसन्धिः अस्ति। उत्तमम्। धन्यवादः। तो पश्यतु, पदच्छेदः प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिम् आचरेः निषण्णायां निषीद अस्यां पीताम्भसि पिबेः अपः। संधि निषीद अधिकम अस्यां सवर्ण दीर्घ संधि पिबेः अधिकम अप विसर्गस्य रेफादेशः। इदानीं वयं अनुस्वार संधि विषये न वदामः, यतोहि बहुकालेभ्यः वयम् अस्य पठनं कुर्वन्तः स्मः। अनेन वयं सर्वे, भवन्तः सर्वे जानीयुः इति मन्ये। मया अनुस्वार संधि विषये मया न उक्तं, परन्तु यत्र यत्र भवति तत्र तत्र भवता ज्ञातव्यं खलु। सामान्यार्थः यदा मया उक्तं, यदा इयं नन्दिनी चलति तदा भवान् अपि चलतु, यदा तिष्ठति तदा भवान् अपि तिष्ठतु, यदा उपविशति तदा भवान् अपि उपविशतु, यदा जलं पिबति तदा भवान् अपि जलं पिबतु। सरलः श्लोकः अस्ति। अत्र धेनोः अनुकरणं केन प्रकारेण करणीयम् इति मुनिः दिलीपम् उवाच। यदा इयं नन्दिनी प्रचलति तदा त्वमपि प्रचल, यदा सा तिष्ठति तदा तिष्ठ, एवं यदा उपविशति तदा उपविश, यदा जलं पिबति तदैव त्वमपि जलं पिब, एवं छायावत् एनाम् अनुसर, तथा निरन्तरं सेवां कुरु इति। गामस्थित्यै गत्यै उपवेशनाय जलपानाय वा बाध्यां मा कुरु, न चापि ताम् एतेभ्यः निवारय इत्यर्थः। So you should not stop her from doing anything. Let her do whatever she wants to do. You should not become a badha in whatever she wants to do. Okay? Because keeping in mind that you are her sevaka and not Swami. You should move on when she moves on, stand when she stands, sit down when she does so, and drink water when she has done the same. अन्वयार्थं पश्यामः। अस्याम् एतस्यां नन्दिन्यां प्रस्थितायां प्रचलितायां सत्यां. So we are doing a sat saptamyah prayogah. So satyam will be there by default. Pratishthethaha tvam prasthanam kuru prachalatu iti. Sthitayam gamanat nivruttayam satyam. गमन क्रिया अस्ति तस्मात् निवृत्तिः भवति. निवृत्ति is stoppage. When you are stopping your gaman kriya, when she stops her gaman kriya, you also stop yours gaman kriya. Simple. Sthirayam sthitim acharehe gamanat nivrittim kuryaha tishtha. So gamana karyam eka kriya prachalati tasmat nivritti kuru.
इति। निषण्णायाम् उपविष्टायां सत्यां यदा सा उपविशति त्वम् अपि उपविश। निषीद उपविश। पीताम्भसि यदा सा जलं पिबति तदा एव जले पीते। सो दिस इज अ सप्तमी, सप्तम्याः प्रयोग। जले पीते सति त्वमपि जलं पिब। पीताम्भसि अपः जलं पिबेः पानं कुरु। पिबेः पानं कुरु। एतेषु यथा उक्तं चत्वारि क्रियापदानि सन्ति। एतेषु क्रियापदेषु त्रीणि क्रियापदानि विधिलिङ्गलकारे वर्तते, एकं क्रियापदं लोट् लकारे अस्ति। अस्तु, अत्र सत्या भगिनी वाक्यस्य विश्लेषणं करोति वा? आं महोदय। क्रियापदानि प्रतिष्ठेताः, निषीद and पिबेः, आचरेः। उत्तमं। चत्वारि क्रियापदानि and प्रथमा विभक्तौ अस्ति वा? नास्ति वा? न महोदय। अस्तु। सप्तमी विभक्ति मध्ये पितायां प्रस्थितायां पीताम्बसि निषीदास्यां दास्याम् अस्यां सप्तमी विभक्ति। निषण्णायां निषण्णायां अपः द्वितीया विभक्तौ द्वितीया विभक्तौ स्थितिम् अपः अपि द्वितीया विभक्तौ। अपः द्वितीया विभक्ति। क्रियापदानि सन्ति प्रतिष्ठेताः आचरेः निषीद पिबेः। विभक्ति प्रथमा विभक्तौ त्वम् इति अस्माभिः अध्याह्रियते। त्वम्। द्वितीया अपः स्थितिं। भावलक्षणा सप्तमी अस्ति चेत् इतानि पदानि सप्तम्यां भवति। उपस्थितायां, स्थितायां, निषण्णायां, पीताम्भसि, अस्याम्। इदानीम् अन्वयः यतोहि चत्वारि क्रियापदानि सन्ति, एकेन क्रियापदेन एकैकस्य अन्वयः भवति। दण्डान्वयः इति वयं वदामः। So there are two types of anvaya called khandanvaya and dandanvaya. So if there is one kriyapada in the entire shloka, we can take the entire shloka take one kriyapadam and do the entire anvaya. If there are more than one kriyapadam, we can take individual kriyapadam and do the individual anvaya with that, and then combine the four anvayas together. So here there are four kriyapadam, so four dandanvayah. One is two types of anvaya. Khandanvayah. Khanda. Khanda means pieces, like pieces. that. The complete portion. And here is dandanvayah. Pratishthethaha iti kriyapadam. Prasthitayam pratishthethaha. तो अस्याम इति कर्ता भवति। उपस्थितायां प्रतिष्ठेताः. So your kriya is totally dependent on another person's kriya. Here, whatever in the Bhavalakshana Saptami, your kriya or any other kriya, when it is dependent on any other kriya, then we can use the Sat Saptami. It's a very beautiful usage in Sanskritam. Try and practice the use. It's a very beautiful usage. Yada tada एतयोः विहायं यदा वयं चेत् नो चेत् अथवा एतस्याः प्रयोगं कुर्मः चेत् निश्चयेन अस्माकं संस्कृतभाषायाः वर्धनं भवति।
अस्यां प्रस्थितायां सत्यां प्रतिष्ठेथाः. So this is the अन्वय. अस्यां प्रस्थितायां satyam. We take satyam as a default by using sat saptami. Pratishthethaha. So when she walks, you walk. आचरेः. आचरेः. किम आचरेः? स्थितिम आचरेः. स्थितायाम असत्याम स्थितिम आचरेः. So when she stops, you also stop. स्थितायाम सत्याम स्थितिम आचरेः. पुनः निषीद. So this kriyapadam is in lot lakar. So विद्यर्थे लोट लकारस्य प्रयोगः अपि भवति, विधिलिंग लकारस्य प्रयोगः अपि भवति. भावलक्षणी सप्तमी. निषण्णायाम अस्याम निषण्णायाम निषीद. So when she sits, you also sit. अस्याम निषण्णायाम निषीद. पीताम्भसि अपः पिबे. पिबेः इति क्रियापदम. किम पिबेः? अपः द्वितीय विभक्तौ. पीताम्भसि सप्तम्याः प्रयोगः, परन्तु अत्र बहुव्रीहि समासः अस्ति. पीतम् अम्भः ययासा पीताम्भा इति सकारान्त शब्दः. सो आकांक्षा क्रमः वयं कुर्मः. प्रतिष्ठेताः प्रस्थानं कुरु. कदा प्रस्थानं कुरु? अस्यां प्रतिष्ठायां प्रस्तत्यां प्रस्थानं कुरु. So when she walks, at the time she walks, you also walk. आचरेः. कः आचरेः? त्वम् आचरेः. So this is the reason why we have taken त्वम् as अध्याहार. किम आचरेः? स्थितिम आचरेः. कदा? अस्यां स्थितायां स्थितिम आचरेः. So when she stops, you also stop. So your stoppage is depend on her stoppage. Not, you cannot stop by yourself. निषीद. उपविश. त्वमपि उपविश. कदा? उपविश. अस्यां निषण्णायां त्वं निषीद. So whenever she sits, you also sit. पिबेः. त्वं पिबेः. किम पिबेः? अपः. कदा पिबेः? अस्यां पीताम्भसि. So whenever she drinks water, you also drink. Complete sampurna अन्वयं कथं भवति? अस्यां प्रस्थितायां प्रतिष्ठेथाः. स्थितायां स्थितिम् आचरेः. निषण्णायां निषीद. पीताम्भसि अपः पिबेः. अवगन्तुं शक्नुवन्ति वा सर्वे? अस्मिन् कोऽपि सन्देहः नास्ति वा? व्याकरणशान् पश्यामः. महोदय, अत्र आं महोदय, पीताम्बसी इति पदं नन्दिनी, it refers to Nandini, right? But you told पीताम्बसी इति नपुंसकलिंग पदं, but it is स्त्रीलिंगं न भवति. अम्भ इति नपुंसकलिंग, अम्भस् इति सकारान्त नपुंसकलिंग शब्द. परन्तु here is पीतम अम्बः ययासा. So we are referring to the person or a thing who has drank this water. We are not referring to the water, but the person or an animal who has drank this water, who has drunk this water. So here Pitambasi is a striling, but Ambhas is a Napunsaklinga Shabda. Then Pratipadigam kim mहोदय? Pitambasi पीताम्भस् इति प्रातिपदिकं भवति. पीताम्भा इति प्रथमा विभक्तौ. पीताम्भाः. अस्तु महोदय. यथा चन्द्रमा, चन्द्रमस् इति प्रातिपदिकं. चन्द्रमाः इति भवति. अंगिरस् इति अस्ति. अंगिराः, अंगिरसौ, अंगिरसः, तादृशम्. अस्तु महोदय. प्रस्थितायां. प्र अधिकं स्था, गति निवृत्तौ प्लस कता प्रत्यय.
आकारांत स्त्रीलिंग सप्तमी एकवचनम प्र उपसर्ग पूर्वकम ष्ठा धातोः ततः प्रत्ययः. Now here you see one thing, when ष्ठा is preceded by a upasarga like pra, ava, sam and vi, so it changes its form to atmanepadam. Stha, it changes the form to atmanepadam when it is preceded by sama, ava, pra and vi upasarga. So we have these words like santisthate, pratisthate, vitishthate. So accordingly, please do keep it in mind. Pratishthethaha. So we have this thing. Why it has become an Atmanepadi Rupam? Because Shtha iti Parasmaipadi Dhatu asti. Tari kena karanena Atmanepade Padanam Upyogaha. Anena karanena Atmanepadanam Prayogaha. pra अधिकम स्था धातोः विधिलिंग मध्यम पुरुष एक वचनम परस्थितायाम इति कृत प्रत्ययान्त रूपम अत्र लट लकारे प्रतिष्ठते इति भवति. आत्मनेपदी विधिलिंग लकार मध्यम पुरुष एक वचनम. अवगन्तुं शक्नुवन्ति वा सर्वे? आम् महोदय. When stha dhatu is preceded by this upasarga sama, ava, pra and vi, it will change its form from parasmepadi to atmanepadi, and accordingly the form changes. Like santisthate samaptam bhavati, avatisthate sthira bhavati, pratisthate स्थापना भवति अथवा निर्गच्छति, वितिष्ठते स्थिरः भवति. स्थितायां स्था प्लस क्त आकारांत स्त्रीलिंग सप्तमी एकवचनम. स्थिता इति प्रातिपदिकम. स्थितिम पुनः स्था इति धातो क्तिन प्रत्ययः. कारांत स्त्री द्वितीया एकवचनम. आचरेः आंग इति उपसर्गेण पूर्वकम चर गतौ भक्षणे च इति धातोः विधिलिंग लकार मध्यम पुरुष एकवचनम. आचरेः. निषण्णायां नि उपसर्गेण सह सद शद्रु विशरण गति अवसादनेषु इति धातोः गत प्रत्ययः आकारांत निषण्णा इति प्रातिपदिकं भवति. स्त्रीलिंग शब्द सप्तमी एकवचनम. So I would like to point one thing here. So this is called nishtha in Ashtadhyayi. It refers to two types of pratyaya, kta and ktavatu. Ta and ktavatu are called nishtha in Ashtadhyayi. So when every time Panini wants to say kta and ktavatu, he just uses the word nishtha. Now, there is a sutram which converts the dhatu which have a rakar, refa or dakar, and if there is a nishtha following by nishtha, so the nishtha ta will be converted to nakar. So just write it down. If you want the sutram, I can give you the sutram. रद्धाभ्याम निष्ठातो नः पूर्वस्य त दः. 8-42. रद्धाभ्याम निष्ठातो नः पूर्वस्य च दः. So the dhatu ending with refa or dakara immediately following by a ktavatu pratyaya or kta pratyaya, which is called nishtha, there should not be any idagamo or any other swar in between. Direct ra, the and ta. So the takara will be converted into nakara. यथा भिद धातु अस्ति. भिद प्लस क्त
भिन्न, छिद प्लस क्त, छिन्न। ओके, अवगन्तुं शक्नुवन्ति वा सर्वे? महोदय गणे मध्ये स्थापयतु महोदय। एट् अनन्तरं टु 42 अष्टाध्यायी सूत्रं रदाभ्यां निष्ठातो न पूर्वस्य च दः। I will write it down and share, or if you want, you can just check it. Radabhyam nishthato na purvasya cha daha. So the dhatu ending with repha and dakara, the nishtha pratyayas will be converted to nakara. The takara will be converted to nakara. अस्तु, आचरेः निषण्णायाम् अस्माभिः दृष्टं। निषीद नि उपसर्गेण सह सद इति धातोः कर्तरि लोटि मध्यम पुरुष एकवचनम्। अस्यां मकारान्त इदं शब्दः सर्वनाम शब्दः स्त्रीलिंग सप्तमी एकवचनम्। पीताम्भसि, पीतम् अम्बः यया सा पीताम्भाः तस्यां, बहुव्रीहि समासः। सकारांत स्त्रीलिंग शब्द सप्तमी एकवचनम्। Ambhasi, as I have told, Ambhasi is a sakaranta. Ambhas shabda, tasya saptami vibhakti Ambhasi. Napunsak lingi shabda Ambhas. But here it is Pitambha. It is refers to Nandini. So Yayasa Pibehe Pa Pane iti dhatoho vidhiling lakar madhyam purush ekvachanam kartari parasmaipadi अपह पकारांत अप शब्दः स्त्रीलिंग द्वितीय विभक्तौ नित्य बहुवचनांत शब्द अस्य प्रथमा विभक्तौ आपः भवति। आपः अपः अभ्भिः अभ्यः अभ्यः अपाम् अप्सु हे आपः। अस्तु, एतस्मिन् श्लोके कोऽपि सन्देहः अस्ति वा? सरलः श्लोकः एव अस्ति। प्रस्थितायां प्रतिष्ठेथा स्थितायां स्थितिमाचरेः निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः। अग्रे गच्छामः वा? आं महोदय। इदानीं त्वया सेवा करणीया इति तो सत्यमेव, परन्तु तव पत्न्या अपि करणीया। निर्निन्याः सेवा तव पत्न्या अपि करणीया। कथम् इति चेत् वधूर्भक्तिमती चैनामर्चिता अर्चितामाप्तपोवनात्। कृपया म्यूट भवन्तु। वधुर्भक्तिमती चैनामर्चितामातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि। वधुर्भक्तिमती चैनामर्चितामातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि। तत्र वसिष्ठः किं वदति? तव पत्न्या अपि तस्याः आराधना क्रियते,
bhaktimati sati. So you should have a faithful, right? Just cannot do the job for the sake of doing it. Vaduhu bhaktimati sati enam architam. So in the tapovanat yada sa ashrame bhavati tada धूपगन्धमाल्यादिभिः तस्याः पूजा करणीया यथा प्रातःकाले सः वनाय गच्छति भोजनाय गच्छति तर्हि आतपोवनात् पर्यन्तं ताम् अनुगच्छतु इति अपि वदति। अनन्तरं यथा सायङ्काले सा प्रत्यागच्छति तदा आश्रमस्य सीमायां स्थित्वा तस्यां पुनः आवकारम् अथवा सत्कारं करणीयम् इति सा वदति। So what he tells that your wife also has to participate in this puja. First, she has to be Pavitri son. She has to be faithful, right? Faithful in doing the puja. Bhaktimati, Saddhavati, Sati, etam pujam karaniyam iti. आदौ यथा सा आश्रमे भवति नंदिनी आश्रमे भवति तर्हि गन्धमाल्यादिभिः तस्याः पूजा करणीया। प्रभाते सा भोजनाय वनं गच्छति तस्मिन् समये तपोवनस्य सीमापर्यन्तं ताम् अनुगच्छेत् इति वदति। पुनः यदा सायङ्काले सा प्रत्यागच्छति तर्हि आश्रमस्य सीमा द्वारं पर्यन्तं गत्वा तस्य आदरपूर्वकं सत्कारं कुर्यात् इति अपि सा वदति इति सा वसिष्ठः वदति। So I have given both of you how to act, how to please her. Now it is up to you how best you can do it. Okay. Vadhur bhaktimati chainamarchita matapovanat prayata prataranvetu sayam pratyudbrajedapi. कोऽपि वदति वा अनुवदति वा? अहं वदामि वा महोदय? आं करोतु। वधूर्भक्तिमती चैनामर्चितामातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युत्व्रजेदपि। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि महोदय। वधूर्भक्तिमती चैनामर्चिता मातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युत्व्रजेदपि। उत्तमम्। धन्यवादः। अन्य कोऽपि? अहं वदामि। हाँ वदतु महोदय। मधुर्भक्तिमती चैनामर्चितामा तपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युत्व्रजेदपि। मीना महोदया अत्र चित्रं मा कुरु। Somebody is drawing the lines. I don't. Yeah, but how should I stop her doing? I don't think somebody can draw the lines. I think Mena's name is coming. Mena. Mena. अस्तु। पदच्छेदः कः करोति? अहं करोमि वा महोदय? विजया भगिनी करोतु कृपया। वधूः भक्तिमती च येनाम् अर्चिताम् आ तपोवनात् प्रयता प्रातः अन्वेतु सायं प्रति न समस्तपदमस्ति प्रत्युद्व्रजेदपि। प्रत्युद्व्रजेत् अपि। आतपोवनात् इति पदमस्ति। आङ् इति
tapovanat. So join the abhividhi and maryada. So it becomes a samasa. A tapovanat. या अस्माभिः पूर्वं दृष्टम् आसमुद्रक्षितीशानाम् एतेषां राज्यम् आसीत् आसमुद्रं क्षितीशानां. सो समुद्र अभिविधि इंक्लूडिंग समुद्रम या तपोवन पर्यन्तम. ओके. वधुः भक्तिमती च एनाम् अर्चिताम् आ तपोवनात् प्रयता प्रातः अन्वेतु सायं प्रत्युद्व्रजेत् अपि. संधि विषये कोऽपि वदति वा? अहं वदामि महोदय. अन्येभ्यः अवसरं दातव्यं खलु अस्माभिः. जल्पा भगिनी प्रयत्नं करोति वा? आं महोदय, नमो नमः. नमो नमः. वधूः भक्तिमती च एनं न संधि संधि करणीय. संधि विषये वक्तव्यम्. संधि विषय संधि प्रकारः वदतु एव. कः संधि तथा तस्य प्रकारः. अस्तु. वधूः भक्तिमती विसर्गस्य रेफादेशः. उत्तमम्. च एनम् अर्चितामा. च एनं वृद्धिसन्धि. एनाम्. च एनां वृद्धिसन्धि. एनाम् अर्चितामा. तपोवनात्. अर्चितामा नास्ति, अर्चिताम् आ. अर्चिताम् आ तपोवनात्. अस्तु अस्तु. प्रयता प्रातरन्वेतु. प्रातः अन्वेतु. उत्तमम्. विसर्गस्य रकारः भवति. रेफादेश. should not say रकारः, रेफादेशः. रेफादेशः. अस्तु. सायं प्रत्युद्व्रजेत् अपि. प्रत्युः व्रजेत् अपि. प्रतिः. ध्यानेन. प्रतिः न प्रति यकार यणसन्धि अस्ति पर प्रति अधिकम् उत अधिकं व्रज व्रजेत. प्रति अधिकं किम्? उत. अस्तु. प्रति उत व्रजेत. व्रजेत अपि. व्रजेत अपि जस्त्वसन्धि. उत्तमम् उत्तमम्. इदानीं भगिनी एकं वदतु. मया पूर्वमपि उक्तमस्ति. प्रातः अधिकम् अन्वेतु. अनयोः मध्ये रेफादेशः कथम् आदेशः भवति? वयं सामान्यरीत्या किं कुर्मः? रामः अगच्छत्. पश्यतु अत्र रामः अगच्छत्. सामान्यरीत्या वयं किं कुर्मः? रामो गच्छत्. अत्र विसर्गस्य उकारः भवति, अनन्तरं गुणादेशः भवति, अनन्तरं पूर्वसूपसन्धिः भवति. अत्रापि समान एव परिस्थितिः अस्ति. प्रातः अधिकम् अन्वेतु. तर्हि रेफादेशः कथं कुतः आगच्छति? सकारस्य पूर्वे नहीं. आदि विसर्गस्य सः भवति, अनन्तरं रकारः भवति. तत्र सर्वत्र भवितुम् अर्हति खलु. रामः आगच्छति, रामः अगच्छत्, तत्रापि भवितुम् अर्हति. न जानामि महोदय. अन्य कोऽपि मया उक्तमासीत् खलु. यदा अव्ययानि सन्ति, यथा पुनः प्रातः अनन्तरं विसर्गः भवति, तस्य अनन्तरं यदा अकारः भवति चेत् तत्र विसर्गस्य रेफादेशः भवति. पुनरत्र, पुनरुवाच.
अत्र पुनः एकवारं महोदय पुनः एकवारं वदतु। अत्र प्रातः पुनः एते अव्ययानि भवन्ति खलु। सो अन्वयः भवति चेत् यदा अकारः अनन्तरं विसर्गः भवति तत्रापि रेफादेशः एव भवेत्, न तु उकारादेशः। So when अकारस्य पूर्व विसर्गः अस्ति तर्हि तत्र प्रातः पुनः एते अव्ययानि सन्ति खलु. So these are avyayam. So these are anvayam and fully formed padam. So it is not a part of a padam, it's a fully formed padam and avyayam, and is followed and having a visarga like punaha, prataha. So and that it is followed by any other swara, it will always have a refadesha. Anvaya condition is anvaya as well as Plus purna padam. अन्वयः definitely purna padam with पदान्ते पदान्ते विसर्गः स्यात् अधिकम अच्, so visarga becomes ra. Refadesha. So in Sanskritam we have given a special status to the each and every varna, like we say akara, ikara, pakara. So this is an kar pratyaya we are using, and for the refa is an if pratyaya. So we are giving them special sammananam. So when we telling, because just to we are not confused with r as in swara and r in vyanjana. So that is why r is called rikara is in swara and r in vyanjana is called refa. So keep it in mind always, not r, rikara, but refa. When you are using a refa, so the other person who is listening, you have a clear understanding in mind that you are talking about vyanjana and not a swara. Okay. धन्यवादः। अवगन्तुं शक्नुवन्ति वा सर्वे? आं महोदय। अस्तु, अत्र पश्यन्तु सन्धिः वधुः अधिकं भक्तिमती विसर्गस्य रेफादेशः च अधिकम् एनां वृत्तिसन्धिः प्रातः अधिकम् अन्वेतु विसर्गस्य रेफादेशः प्रति अधिकम् उत् यणसन्धि प्रत्युत् उत् अधिकं व्रजेत् जष्ट्वम् अधिकं व्यजेत् अत्रापि सन्धि अस्ति, मया न लिखितमस्ति अत्र. When visarga follows underived anvayam, even it is a hrasva akara, visarga will get a refadesha when followed by swara or mrudivanjana. Punaha adhikam api punarapi. सामान्यार्थं पश्यामः. स्नुषा सुदक्षिणा अपि भक्त्या नन्दिन्याः पूजां करोतु इति उपदिशति. पूजां कृत्वा तपोवनस्य सीमापर्यन्तं नन्दिनीम् अनुगच्छतु. पुनः सायंकाले अस्याः नन्दिन्याः प्रत्यागमने समये तपोवनस्य सीमायां स्थित्वा स्वागतपूर्वकम् आश्रमम् आनयतु. वही स्नुषा कुलवधुः सुदक्षिणा प्रातः काले भक्तिवेता शुचि च सती नंदिनीं संपूज्य तपोवन पर्यन्तं ताम् अनुगच्छतु. सायंकाले ताम् तपोवन प्रदेशात् सत्कार पूर्वकं ताम् आश्रमं प्रति आनयतु. And let this our daughter-in-law too, being pure and full of devotion, follow her after she is worshipped in the morning as far as the bounds of this penance grove, ashramam, and also advance thither in the evening to receive her. So pratyudgachati is to go and receive someone. Yada asmakam grihe graham atithayah agachanti vayam utthaya tam anetum gachamah khalu. So this is called
invite, or we can take we giving the adaram, satkaram, sammananam kurmah. So you please do come and we take it inside our home. So you also have to do the same thing. अन्वयार्थं पश्यामः. वधुः स्नुषा भक्तिमती भक्त्युपेता सती श्रद्धावती प्रयता पूता पवित्रा च सती एनाम् इमां नन्दिनीम् अर्चितां पूजिताम् आतपोवनात् तपोवन पर्यन्तम् प्रातः प्रभाते प्रातः काले अन्वेतु अनुगच्छतु सायं दिनान्ते संध्या समये प्रति उद्व्रजेत प्रत्युद्गच्छेत. So you get up and go, or she should get up and go and receive her when she comes back in the evening. अवगन्तुं शक्नुवन्ति वा सर्वे? आं महोदय. भवानी महोदया अद्य तूष्णीं भवति. किमर्थं तूष्णीमस्ति? नमस्ते महोदय, सर्वेभ्यः नमो नमः. नमो नमः. केन कारणेन न वदति अद्य? गृहकार्यं कुर्वन्ती अस्मि, अतः एव तूष्णीं भवामि. वक्तुं मध्ये मध्ये वक्तव्यं खलु? अस्तु, वक्तुम् इच्छामि, करोमि, प्रयत्नं करोमि. अस्तु अस्तु, वदिष्यामि. धन्यवादः. वाक्यविश्लेषणं कुर्मः. अस्मिन् श्लोके क्रियापदद्वयम् अस्ति. उद्व्रजेत् अनन्तरम् अन्वेतु. क्रियापदद्वयम् अस्ति अत्र. प्रत्युद्व्रजेत् एंड अन्वेतु. विभक्तौ प्रथमा विभक्तौ वधुः सती भक्तिमती प्रयता. प्रयता इज पवित्रा. वधुः सती भक्तिमती प्रयता. द्वितीया एनाम अर्चिताम. पंचमी आतपोवनात्. अव्ययानि प्रातः च सायम् अपि. एकवारं शेयर स्टॉप सती कृत्वा. कुत्र भवति श्लोकमध्ये? सती इति पदं प्रथमा विभक्ति. सती. When we are using like sun and sati, we take it as a continuous thing, right? Like sun, bhaktiman, sun. So being in the state of, so we have taken as adhyahara. For a striling shabda, it is sati. Pulling shabda, sun. Prathama vibhakto. Kshatranta shabda. So Mahoday, we need not put that sati in brackets there, because we have not yet done the anvaya, right? This I'm just आकांक्षां कुर्मः, वाक्यविश्लेषणं कुर्मः. यदा वयं तस्य अन्वयं कुर्मः तथा कौंस मध्ये एव भवेत्. Can you still see the annotation done? Mahoday, it is still there. पुनः अहं शेयर करोमि एकवारं. Now okay? इदानीं सम्यक् अस्ति महोदय. अन्वेतु. अन्वेतु अनुगच्छतु. का अन्वेतु? वधूः अनुगच्छतु. कीदृशी वधूः? भक्तिमती. So bhaktimati is the visheshana of vaduhu. Punaha कीदृशी वधूः? प्रयता शुचिः. काम अन्वेतु एनाम.
कीदृशीम् एनाम् अन्वेतु अर्चिताम् नन्दिन्याः विशेषणम्। कदा अन्वेतु प्रातः कियत् पर्यन्तम् आतपोवनात् अन्वेतु इति प्रथमस्य क्रियापदस्य अन्वयः। अवगन्तुं शक्नोति वा सर्वे? प्रत्युद्व्रजेत् इति क्रियापदं प्रत्युद्गच्छतु। का प्रत्युद्व्रजेत्, सा प्रत्युद्व्रजेत् वधूः इति अस्माभिः दृष्टम्। कदा प्रत्युद्व्रजेत्, सायं इत्यपि अव्ययमस्ति, सायं प्रत्युद्व्रजेत्। सो संपूर्णान्वयं वयं विल बी वधूः भक्तिमती प्रयता च सती अर्चिताम् एनां प्रातः आतपोवनात् अन्वेतु सायमपि प्रत्युद्व्रजेत्। अत्र पश्यतु, सती इति कंस मध्ये अस्ति। वधूः भक्तिमती प्रयता च सती अर्चिताम् एनां प्रातः आतपोवनात् अन्वेतु सायमपि प्रत्युद्व्रजेत्। So in the morning she goes, first she do the puja of her, then go behind her till Tapovanam, and when she comes back from the jungle, so be in the sima or the boundary of the ashrama and bring her inside to the ashrama. व्याकरणंशाः समासश्च। इदानीम् अहं सर्वान् आह्वयामि, एकमेकं कृत्वा वदेत्। वधूः इति पदस्य वदति वा कोऽपि? वधूः वदतु। वदतु सत्या भगिनी। स्त्रीलिंग वधूः शब्दः। स्त्रीलिंगं प्रथमा विभक्ति एकवचनम्। उकारान्त स्त्रीलिंग प्रथमा विभक्ति एकवचनम्। उकारान्त स्त्री। भक्तिमती भक्तिः अस्याः अस्ति इति मधुपद प्रत्यय। भक्तिमती अस्य लिंग वचनम विभक्ति लिंगम प्रथमा विभक्ति स्त्रीलिंगम एकवचनम्। उत्तमम्। भक्तिमत् इति प्रातिपदिकम्। भक्तिमती एव प्रातिपदिकम्। भक्तिमती यथा नदी शब्दवत् भवति खलु। या भक्तिमत् भवति चेत् भक्तिमान् इति पुल्लिंग शब्द भवति। भक्तिमती भक्तिमत् इति नपुंसकलिंगे अपि भवति। This is nothing but addition of a stri pratyaya for strilinga. Okay. So when we are adding a pratyaya to make a strilinga shabda, so it no longer takes an original pratipadikam. नदी लाइक नदी शब्दवत् महोदय। नदी नद्यो नद्यः। अज अस्ति, अज इति शब्द, तस्मात् वयं आकार टाप इति प्रत्यय स्त्रीलिंग प्रत्यय स्त्री प्रत्यय योजयामः, तर्हि अजा इति प्रातिपदिकं सिद्ध्यति। So it does not no longer is a aja, it becomes aja. So this aja will be the pratipadikam. अस्तु महोदय। प्रयता आकारान्तक स्त्रीलिंग शब्दः प्रथमा विभक्ति एकवचनम्। प्रयता तस्य कथं प्रादुर्भावः भवति वक्तुं शक्नोति वा? महोदय व्याकरणंशेन प्र उपसर्गेण सह यत् इति धातोः यत् अच् प्रतिप्रत्ययः।
यत् धातोः अच् प्रत्ययः आकारान्त स्त्री प्रथमा एकवचनम्। अस्तु, इदानीम् एनां का वदति? एनां भुवनेश्वरी भगिनी, दकार एकं भुवनेश्वरी भगिनी वदति वा? अस्तु, सत्या भगिनी भवती अपि वदतु। दकारान्तः स्त्रीलिङ्गः एतत् शब्दस्य द्वितीया विभक्ति एकवचनम्। एतत् शब्द वा स्त्रीलिङ्गम्? इदं शब्द? एतद्। एतद् महोदय। एषा एषा एतद् दकारान्त एतद्। एषा इति प्रथमा विभक्ति रूपम्। इदं शब्दः मकारान्त इदं शब्द स्त्रीलिंग द्वितीया। मकारान्त। So when you say etad shabda is etam, etad shabda is etam, this is enam. Even in etad shabda, Mahodaya, two forms we are Okay, using, etam and enam. Okay. Two forms are there. In Pravesha book, in both it is there, Mahoday. Etad. Okay. Etad astu. Idam. Etam enam astu. But we don't know where to use. I don't know. For Esha, it is enam. Etad shabdam. For Iyam also is there, Bhagini. Dvitiya. Idam shabda. For Idam also, Dvitiya vibhakti enam. Imam enam. इमामस्य मया लिखितमस्ति यत् इनाम एनाम इदं शब्द मकारान्त शब्दस्य स्त्रीलिंग शब्द मया स्वीकृतमस्ति। अस्तु, अर्चिताम्। हरि ओम महोदय, क्षम्यतां महोदय। हरि ओम, नमो नमः। नमो नमः। हाँ, नमो नमः। अर्चितां वदतु। अर्चितां, हाँ, इक्तप्रत्यय महोदय। अर्चितां अपि अर्च इक्तप्रत्ययम्। पुनः एकवारम्। अर्च इक्तप्रत्ययम्। नहीं, so when I say प्रत्ययः कः, तस्य उत्पत्तिः कथं भवति, so you have to say धातु if you know and प्रत्यय if you know, then लिंग विभक्ति वचनम्। तत्र अर्चिता इति पदमस्ति, तत्र अर्च इति धातोः क्तः प्रत्ययः भवति, अनन्तरं तस्मात् स्त्री प्रत्ययः भवति, अर्चिता इति। इदानीं तस्य लिंग विभक्ति वचनं वक्तव्यम्। अर्चिताम् इति अस्ति। अर्चितां स्त्रीलिङ्गपदं द्वितीया विभक्ति एकवचनम्। उत्तमम्। अस्तु, आ इति आङ् मर्यादाभिविध्योः इति सूत्रमस्ति। मर्यादा अभिविधि द्वयोः अपि सूचयति। मर्यादा तथा अभिविधि एतयोः अर्थयोः प्रयुक्त आङ् शब्दः पञ्चम्यन्तेन सुबन्ते सह विकल्पेन समस्यते। सो आ तपोवनात्, आ वनात्, आ समुद्रं पंचमी अन्ते भवति। अव्ययी भाव समासः च भवति। So when you are adding a to a particular namapadam, it will give us a meaning of panchami vibhakti, including or up to. तपोवनात् अकारांत नपुंसकलिंग तपोवन शब्द पंचमी एकवचनम। प्रयता प्रयत अच आकारांत स्त्री प्रथमा एकवचनम। प्रातः अव्ययम। अन्वेतु अनु उपसर्गेण सह इणगतौ इति धातोः लोट लकार परस्मैपदी प्रथम पुरुष एकवचनम।
So inagato dhatu is very used very everywhere. Almost we find similar usage like udeti. उत इति धातोः इणग उत इति उपसर्गेण सह इणगतो धातुः अस्य प्रयोगः उदेति उदितः उद्यन्ति चन्द्रः उदेति सो ईतः एति ईतः अन्ति इति रूपाणि भवन्ति प्रत्युद्व्रजेत् प्रति अधिकम उत अधिकम ब्रजगतौ इति धातोः कर्तरि विधिलिंग प्रथम पुरुष एकवचन प्रत्युद्व्रजेत् व्रजेत् प्रत्युद्व्रजेत् अपि अव्ययम् एतस्मिन् शंका अस्ति वा कापि पुनरेकवारं वदतु महोदय अनु इति उपसर्गम् अत्र so in gato dhatu is a very powerful dhatu used very everywhere. I mean, you can use it everywhere. In short, like by using a different upasarga, its meaning changes. But generally, in the gatyarthaka also it comes like udeti, chandrama udeti, akashe udeti. So ut iti dhatu iti upasargena sa inagato dhatu. So अत्र रूपं कथं भवति एति इतः यन्ति अन्ति एति इतः अन्ति एण गतो धातु लट् लकार रूपं प्रथम पुरुष लट् लकार रूपं सो उदेति उदितः उद्यन्ति So wherever we are using ye iti varna, so we are using in iti pratyaya. Not always. No. Not always. Okay. But we have to keep this in mind that in dhatu is a very powerful dhatu, and majority we find its usage in many places. अस्तु एकवारं श्लोकस्य पारायणं कुर्मः वधूर्भक्तिमती चैनामर्चिता मातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि एकादश इदानीम् 91तमः श्लोकं पश्यामः समयः अस्ति खलु समापयामः किं समयः अस्ति महोदय वयं समापयामः इदानीं कियत् कालं पर्यन्तं करणीयम् इति अपि सः वदति आप्रसादात् यावत् पर्यन्तं सा न प्रसीदति अथवा तु तव मनोरथ सिद्धि न भविष्यति तावत् पर्यन्तम् एतादृशम् अनुसरणं करणीयम् त्वया अनुसरणम् अनुगमनं करणीयम् यथा सा गच्छति गन्तव्यम् यथा सा उपविशति उपवेष्टव्यम् यथा खादति खादव्यम् एतानि दशानि कार्याणि त्वया करणीयम् त्वया तव पत्न्या अपि तस्याः पूजा करणीया प्रातः यदा सा भोजनाय गच्छति तस्याः अनुगमनं करणीयं पुनश्च यदा प्रातः सायंकाले पुनरागच्छति तस्मिन् समये तस्य स्वागतं करणीयम् इदानीं कियत् कालं पर्यन्तम् आप्रसादात् यावत् पर्यन्तं सा प्रसन्ना न भवति इदानीम् इत्याप्रासादतास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पीतेव धुरिपुत्रीणाम् इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पीतेव धुरिपुत्रीणाम् इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पीतेव धुरिपुत्रीणाम् एकवारं कोऽपि वदति
अहं वदामि वा महोदय? हाँ वदतु। इत्या प्रसादादस्यास्त्वं परिचर्या परो भव अविघ्नमस्तु ते स्थेयाः पितेव दुरिपुत्रिणाम्। उत्तमम् उत्तमम्। धन्यवादः। एतस्मिन् पदे मया अपि दोषः कृतमासीत् इत्यस्या प्रसादास्यास्त्वं भवत्या बहु शुद्धम् उक्तम्। अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि महोदय। वदतु। इत्या प्रसादादस्यास्त्वं परिचर्या परो भव अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रिणाम्। उत्तमम्। अन्य कोऽपि? अस्तु। कियन्तं कालं पर्यन्तं करणीयम् इति चेत् आप्रसादात् पर्यन्तं परिचर्या परो भव। परिचर्या सेवानिरतं भव। एवं कार्यं करणीयम् इति तस्याः सेवा करणीया। कियन्तं कालं पर्यन्तं यावत् सा न प्रसीदति। पुनः वसिष्ठः आशीषा अपि ददाति यत् अविघ्नमस्तु। यदा तं व्रतम् आचरति तस्मिन् कोऽपि विघ्नः मास्तु इति सः आशीषं प्रयच्छति। पितेव धुरिपुत्रीणां त्वमपि पुत्रीवान् भव। यदा तव पिता आसीत्, पितामहः आसीत्, प्रपितामहः आसीत्, ते सत्पुत्रवन्तः आसन्। इदानीम् अहम् आशीषं यच्छामि यत् त्वमपि पुत्रवान् भवतु इति। यथा तस्य मनोरथः आसीत् खलु मम पुत्र भवेत् इति। त्वम् अपि पुत्रवान् भवतु, तव व्रतम् अपि अविघ्नम् अस्तु इति वसिष्ठः आशीषं यच्छति। अत्र पुत्रीणाम् इति पदमस्ति। कोऽपि विवक्षति वा एतस्मिन् विषये? पुत्रीणां षष्ठी इनि प्रत्यय षष्ठी बहुवचनं। परन्तु अर्थः कः? पुत्री अस्य अस्ति इति। पुत्री अस्य अस्ति वा? पुत्री अस्ति न, पुत्रः। तुम्हारे समान ही तुम्हारा पुत्र हो ऐसा अर्थ है। पुत्रः यस्य अस्ति, यदा गुणः अस्य अस्ति इति गुणी, पुत्रः अस्य अस्ति इति पुत्रीन् शब्द। तुम्हारे समान ही पुत्र हो ऐसा नहीं होगा सर? नहीं, जैसे तुम्हारे पिता है, जिसके जिसके पुत्र हैं, वो सभी पिताओं के बीच में तुम धुरी समान, मतलब सबसे अग्रसर रहो। पितेव पुत्रीणाम धुरी भव। जितने पिता हैं संसार में या तुम्हारे वंश आगे वंश में पितरों में, उसमें तुम भी अग्रसर रहो, ये अर्थ है इसका। पुत्रीणाम मतलब पुत्रवान, ये पुत्रवान। I got it. Amongst those who have the sons. हाँ, you also become the foremost among them. Yeah. Your son always is also Satputra, like you are for your father. इति पदच्छेदः करोति वा? अहं करोमि वा महोदय? करोतु। इति आप्रसादात् अस्याः त्वं परिचर्यापरः भव अविघ्नम् अस्तु ते स्थितेयाः पिता इव दुरी पुत्रीणाम्। उत्तमम्। सन्धि इदानीं सन्धिविषये। इत्या प्रसादात् इति अधिकं
अप्रसादात् यण् सन्धि अप्रसादात् अनन्तरं जश्व सन्धि प्रसादात् अस्यास्त्वं प्रसाद अस्यास्त्वम् अस्याः अधिकं त्वं सकारादेशः तत्र कस्य प्रसादात् अस्याः अधिकम् कस्य सकारादेशः न महोदय विसर्गस्य सकारादेशः भवु विसर्गस्य सकारादेशः don't just say sakaradesha but which is converted into sakara विसर्गस्य सकारादेशः अस्तु महोदय क्षम्यतां न क्षमां न याचे परिचार्य परो भवः परिचार्य परः अधिकं भवः विसर्गस्य उत्वम् अनन्तरं गुणसन्धि उत्तमं पितेव पिता अधिकम् इव गुणसन्धि उत्तमं सर्वे अवगन्तुं शक्नुवन्ति वा सन्धिविषये कोऽपि सन्देहः नास्ति खलु इति अप्रसादात् अस्याः त्वं परिचर्यापरः भव अविघ्नम् अस्तु ते स्थेयाः पिता इव धुरि पुत्रीणाम् इति सन्धिविषये इति अधिकम् अप्रसादात् यणसन्धिः अप्रसादात् अधिकम् अस्याः जस्त्वं तकारस्य दकार अभवत् अस्याः अधिकं त्वं विसर्गस्य सकारादेशः पुनः परिचर्यापरः अधिकं भव विसर्गस्य उत्वम् अधिकं गुणादेशः स्थेयाः अधिकं पितेव विसर्गस्य उपद्मानीयः पिता अधिकं इव क्षम्यताम् पिता अधिकम् इव गुणसन्धिः अवगम्यते वा शंका नास्ति अस्मिन् न महोदय अस्तु तथा वसिष्ठः वदति यथा अहम् उक्तवान् तथा वरप्रदानपर्यन्तं नन्दिन्याः सेवां करोतु भवतः सर्वे विघ्नाः नश्यन्तु यथा भवतः पिता सत्पुत्रवान् आसीत् तथा एव भवानपि तस्यां पङ्क्तौ अग्रेसरः भवतु धुरि अग्रेसरः भावार्थं पश्यामः मुनिः दिलीपं नन्दिन्याः परिचर्याविधिम् उक्त्वा तम् उपदिशति शुश्रूषया गाम् इमां पोषय तव व्रताचरणं निर्बाधं प्रवर्तताम् श्रेष्ठं पुत्रं प्राप्य तव जनकः इव पुत्रवत्सु उत्कृष्टं स्थानं भज Thus be devoted to her service until she is propitiated. May no obstruction overtake you. May you stand like your father at the head of those who are blessed with worthy sons. Anvayartham pashyamah iti इत्थं त्वं दिलीपः अप्रसादात् वरप्रदानपर्यन्तम् अनुग्रहपर्यन्तम् अस्याः एतस्याः धेनोः परिचर्यापरः शुश्रूषायां मग्नः सेवायां निरतः भवेः. So this is lot lakar and this is vidiling lakar. Te tava dilipasya avignam nirvignam astu bhavatu pita janakah iva yatha putrinam putravatam satputravatam. पुत्रवत् इति प्रातिपदिकं पुत्रवताम् धुरि अग्रे स्थेयाः तिष्ठेः. अन्वयार्थम् एतस्मिन् कोऽपि सन्देहः अस्ति वा? We are just getting the synonyms so that अन्वय can be done. वाक्य विश्लेषणं विवक्षिश्च पश्यामः. क्रियापदानि भव अस्तु स्थेयाः.
प्रथमा विभक्तौ त्वं परिचर्यापरः अविघ्नं पिता। पंचमी आप्रसादात्। षष्ठी अस्याः ते पुत्रीणां। सप्तमी धूरी अव्ययानि इव इति। आकांक्षाक्रमं पश्यामः। भव इति क्रियापदं स्वीकुर्मः। कः भव? त्वं भव। सो त्वम् इति पदम् अस्माभिः अध्याह्रियते। कीदृशः त्वं? परिचर्यापरः। सो निरन्तरः भक्त्यां सेवायां मग्नः, सेवायां निरतः, परिचर्यापरः। कस्याः परिचर्यापरः? अस्याः नन्दिन्याः। कियन्तं कालं यावत्? आप्रसादात्, प्रसादपर्यन्तम्। So we have taken individual kriyapadam, we are doing individual anvaya here. Bhava इति त्वम् आप्रसादात् अस्याः परिचर्यापरः भवः। भव इति। इदानीम् अस्तु। किम् अस्तु इति? अविघ्नम् अस्तु। कस्य? ते, तव अविघ्नम् अस्तु। सो यथा त्वं व्रतम् आचरसि तस्मिन् कोऽपि विघ्नम् अथवा बाधा मा भवेत् इति सः आशीर्वादं ददाति। ते अविघ्नम् अस्तु इति अन्वयः, द्वितीयः अन्वयः। स्थेयाः। पुनः स्थेयाः त्वम् इति अस्माभिः अध्याह्रियते। कर्ता त्वं स्थेयाः। कः स्थेयाः? त्वं। कुत्र स्थेयाः? धुरि। धुरि अग्रगण्या, अग्रे स्थेयाः। केषां धुरि? पुत्रीणां। कः इव स्थेयाः? तव पिता इव। Just like your father has a satputra, you also should be blessed with a satputra. तव पिता इव त्वं पुत्रीणां धुरि स्थेयाः। सम्पूर्ण अन्वयं कथं भवति? इति त्वम् आप्रसादात् अस्याः परिचर्यापरः भव। ते अविघ्नम् अस्तु। पिता इव पुत्रीणां धुरि स्थेयाः। व्याकरणंशः समासश्च इति अव्ययम्। आप्रसादात्, प्रसादम् अभिवाप्य, आप्रसादं तस्मात्। सो आंग मर्यादा अभिविध्य पूर्वमपि दृष्टम्। अव्ययीभाव समासः। प्रसादपर्यन्तम्। अकारान्त नपुंसकलिंग पंचमी एकवचनम्। अस्याः मकारान्त इदं शब्द सर्वनाम शब्द स्त्री षष्ठी एकवचनम्। त्वं दकारान्त युष्मत् सर्वनाम शब्द त्रिषु लिंगेषु समान प्रथमा एकवचनम्। परिचर्यापरः, परिचर्यायां परः, परिचर्यापरः सप्तमी तत्पुरुष। अकारान्त पुल्लिंग प्रथमा एकवचनम्। भव भूसत्तायाम् इति धातोः कर्तरि लोट लकार मध्यम पुरुष एकवचनम् परस्मैपदी। अविघ्नं विघ्नानाम् अभावः अविघ्नं अव्ययीभाव समासम्। अकारान्त नपुंसकलिंग प्रथमा एकवचनम्। अत्र वयं नञ् तत्पुरुष समासः अपि कर्तुं शक्नुमः। अविघ्नं न विघ्नम् इत्युक्ते नञ् तत्पुरुष अपि भवेत्। अस्तु। अस् भूमि इति धातोः कर्तरि लोट लकार प्रथम पुरुष एकवचन परस्मैपदी रूपम्। अस्तु। ते दकारान्त युष्मत् शब्द सर्वनाम त्रिषु लिंगेषु समान शब्दस्य षष्ठी विभक्ति एकवचन रूपम्। ते तव। स्थेयाः, स्था
ष्ठा इति धातोः कर्तरि आशर्लिङ् लकार मध्यम पुरुष एकवचन परस्मैपदी रूपं स्थेयाः। मया कदाचित् विधिलिङ् लकार उक्तं, परन्तु आशर्लिङ् लकार स्यात्, क्षम्यताम्। पिता ऋकारान्त पितृशब्दः पुल्लिङ्ग प्रथमा एकवचन इव अव्ययम्। धुरि धुर् इति रेफान्त शब्दः स्त्रीलिङ्ग शब्द सप्तमी एकवचनम्। पुत्रीणां प्रशस्ताः पुत्राः सन्ति येषाम् इति पुत्रिणः। बहवो पुत्राः सन्ति अथवा सत्पुत्राः सन्ति तेषां। पुत्रीन् इति शब्द नकारान्त पुल्लिङ्ग षष्ठी बहुवचनम्। पुत्र तद्धितान्त पदं पुत्र अधिकम् इनि प्रत्ययान्त शब्दम्। पुत्रिणी भवति चेत् ते स्त्रीलिङ्ग शब्द भवति। पुत्रीन् पुत्रिणी। अस्तु, तर्हि अयं श्लोकः अपि समाप्तः। महोदय, अत्र अन्वयरचना मध्ये सेकेंड पार्ट अस्तु इति अस्ति खलु, तत्र ते इति बहु किमर्थं तत्र ते, कस्य ते? तव अविघ्नं भवतु। So you should not have any problem. तत्र बहुवचनं न एकवचनमेव। अविघ्नं एकवचनं ते तव। ते तव। अस्तु महोदय, अस्तु। एकवारं श्लोकस्य पारायणं कृत्वा वयं कक्षायाः समापनं कुर्मः। कोऽपि वक्तुम् इच्छति वा यत् येन तावत्पर्यन्तं न उक्तम्? वक्तुम् इच्छति वा? अहं वदामि वा? वदतु भगिनि, वदतु। इत्या प्रसादात् स्यात् त्वं परिचर्यापरो भव, परिचर्यापरो भव। अविघ्नं हस्तु ते स्तेयाः। पितेव दुरिपुत्रीणाम्। पुनः एकवारं वदतु। इत्या प्रसादादस्मास्त्वं परिचर्यापरो भव। अविघ्नमस्तु ते स्तेयाः। पितेव दुरिपुत्रीणाम्। पितेव दुरिपुत्रीणाम्। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? समापयामः अन्यथा। अस्तु, तर्हि वयं वर्गस्य समापनं कुर्मः। अग्रिमे रविवासरे पुनः अस्माकं मेलनं भविष्यति। तावत्पर्यन्तं नमो नमः। बहु धन्यवादः महोदय। धन्यवादः। धन्यवादाः।